शरण्ये त्र्यंबके गौरी नारायणि नमोस्तुते। सर्वमंगलमांगल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यंबके गौरी नारायणि नमोस्तुते। कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात्। कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात्। कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात्। महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात्। महादेव्यै च विद्महे च धीमहि तन्नो लक्ष्मी प्रचोदयात्। महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात्। वाग्देव्यै च विद्महे ब्रह्मपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात्। वाग्देव्यै च विद्महे ब्रह्मपत्नी च धीमहि तन्नो वाणी प्रचोदयात्। वाग्देव्यै च विद्महे ब्रह्मपत्नी च धीमहि तन्नो वाणी प्रचोदयात्। असतो मा सद्गमय तमसो मा ज्योतिर्गमय मृत्योर्मा अमृतंगमय। ओम शांति शांति शांतिः। यदक्षरपदभ्रष्टं नात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देवी नारायणि नमोस्तुते। कबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व परमेश्वरि। समस्त पुरुषोत्तमं शरणं नास्ति त्वमेव शरणं मम। तस्मात् कारुण्यभावेन रक्ष रक्ष। ఇగో దీంట్లో ఉన్నాయి మాల అట్లా వాడిపోయింది ఉన్నాయి చాలా ఉన్నాయి. పువ్వులు ఉన్నప్పుడు పెట్టాను. ఇచ్చురా